ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवापाठावल्याः द्वितीयभागस्य चतुर्विंशः पाठः। चतुर्विंशः अकारान्तः पुल्लिङ्गः चतुर्विंशः शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। चतुर्विंशः विशेषणं पाठः विशेष्यः। चत्वारः च विंशतिश्च चतुर्विंशतिः चतुर्विंशतेः पूरणः चतुर्विंशः 24वां पाठ। क्रौञ्च प्रश्नाः। क्रौञ्च प्रश्नाः अकारान्तः पुल्लिङ्गः क्रौञ्च प्रश्नशब्दः प्रथमा विभक्तिः बहुवचनं। क्रौञ्चस्य प्रश्नः क्रौञ्च प्रश्नः ते क्रौञ्च प्रश्नाः। क्रौञ्च के प्रश्न। पुरा किल राज्यभ्रष्टाः पाण्डवाः कदाचित् इतस्ततो अभ्रमन् निवासाय स्थलमन्वेष्टुम्। पुरा अव्ययः किल अव्ययः राज्यभ्रष्टाः अकारान्तः पुल्लिङ्गः राज्यभ्रष्टशब्दः प्रथमा विभक्तिः बहुवचनं। पाण्डवाः अकारान्तः पुल्लिङ्गः पाण्डवशब्दः प्रथमा विभक्तिः बहुवचनं। कदाचित् अव्ययः इतस्ततः अव्ययः अभ्रमन् भ्रमो अनवस्थाने धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। निवासाय अकारान्तः पुल्लिङ्गः निवासशब्दः चतुर्थी विभक्तिः एकवचनं। स्थलम् अकारान्तः नपुंसकलिङ्गः स्थलशब्दः द्वितीया विभक्तिः एकवचनम्। अन्वेष्टुम् अव्ययः। राज्यभ्रष्टाः विशेषणं पाण्डवाः विशेष्यः। राज्याद्भ्रष्टः राज्यभ्रष्टः ते राज्यभ्रष्टाः। प्राचीन काल में राज्य से निष्कासित पांडव किसी समय निवास के लिए स्थल ढूंढने के लिए इधर उधर घूमे। मध्याह्नकाले तैः कृतः कस्यचित् तरोः आश्रयः। मध्याह्नकाले अकारान्तः पुल्लिङ्गः मध्याह्नकालशब्दः सप्तमी विभक्तिः एकवचनं। तैः सर्वनामपुल्लिङ्गः तत्शब्दः तृतीया विभक्तिः बहुवचनं। कृतः अकारान्तः पुल्लिङ्गः कृतशब्दः प्रथमा विभक्तिः एकवचनं। कस्यचित् तरोः कस्यचित् अव्ययः तरोः उकारान्तः पुल्लिङ्गः तरुशब्दः षष्ठी विभक्तिः एकवचनम्। आश्रयः अकारान्तः पुल्लिङ्गः आश्रयशब्दः प्रथमा विभक्तिः एकवचनम्। अह्नः मध्यं मध्याह्नः मध्याह्नस्य कालः मध्याह्नकालः तस्मिन् मध्याह्नकाले। मध्याह्न काल में उनके द्वारा किसी वृक्ष का आश्रय लिया गया। भक्षितानि च सन्निधौ पतितानि काञ्चित् फलानि। भक्षितानि अकारान्तः नपुंसकलिङ्गः भक्षितशब्दः प्रथमा विभक्तिः बहुवचनं। च अव्ययः सन्निधौ इकारान्तः स्त्रीलिङ्गः सन्निधिशब्दः सप्तमे विभक्तिः एकवचनं। पतितानि अकारान्तः नपुंसकलिङ्गः पतितशब्दः प्रथमा विभक्तिः बहुवचनं। कानिचित् अव्ययः फलानि अकारान्तः नपुंसकलिङ्गः फलशब्दः प्रथमा विभक्तिः बहुवचनं। भक्षितानि पतितानि कानिचित् विशेषणानि फलानि विशेष्यः। पास में पड़े हुए कुछ फल खाए गए। परम न कुत्रापि दृष्टं जलम। परम अकारान्तः नपुंसकलिङ्गः परशब्दः प्रथमा विभक्तिः एकवचनं। न अव्ययः कुत्र अव्ययः अपि अव्ययः दृष्टम् अकारान्तः नपुंसकलिङ्गः दृष्टशब्दः प्रथमा विभक्तिः एकवचनं। जलम् अकारान्तः नपुंसकलिङ्गः जलशब्दः प्रथमा विभक्तिः एकवचनं। पर जल कहीं भी नहीं देखा गया। अचिरादेव पिपासया शुष्कमुखीं द्रौपदीं दृष्ट्वा युधिष्ठिरः सहदेवमाह। अचिरात् अव्ययः एव अव्ययः। पिपासया आकारान्तः स्त्रीलिङ्गः पिपासा शब्दः तृतीया विभक्तिः एकवचनं। शुष्कमुखीं ईकारान्तः स्त्रीलिङ्गः शुष्कमुखी शब्दः द्वितीया विभक्तिः एकवचनं। द्रौपदीं ईकारान्तः स्त्रीलिङ्गः द्रौपदी शब्दः द्वितीया विभक्तिः एकवचनं। दृष्ट्वा अव्ययः युधिष्ठिरः अकारान्तः पुल्लिङ्गः युधिष्ठिरशब्दः प्रथमा विभक्तिः एकवचनं। सहदेवम् अकारान्तः पुल्लिङ्गः सहदेवशब्दः
द्वितीया विभक्तिः एकवचनम् आह। ब्रूय व्यक्तायां वाचि धातुः लट् लकार प्रथमपुरुषः एकवचनम्। शुष्कमुखीं विशेषणं द्रौपदीं विशेष्यः। शुष्कं मुखं यस्याः सा शुष्कमुखी तां शुष्कमुखीं। शीघ्र ही प्यास से सूखी मुंह वाली द्रौपदी को देखकर युधिष्ठिर सहदेव से बोला, अयि वत्स, तरुशिखरम् आरुह्य समीक्षस्व, परितः कोऽपि जलाशयः वर्तते समीपे न वा इति। अयि अव्ययः वत्स अकारान्तः पुल्लिङ्गः वत्स शब्दः संबोधन प्रथमा विभक्तिः एकवचनं तरुशिखरम् अकारान्तः पुल्लिङ्गः तरुशिखर शब्दः द्वितीया विभक्तिः एकवचनम् आरुह्य अव्ययः समीक्षस्व। संपूर्वक ईक्ष दर्शने धातुः लोट् लकार मध्यमपुरुषः एकवचनं परितः अव्ययः कः सर्वनाम पुल्लिङ्गः किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः जलाशयः अकारान्तः पुल्लिङ्गः जलाशय शब्दः प्रथमा विभक्तिः एकवचनं वर्तते वृतुवर्तने धातुः लट् लकार प्रथमपुरुषः एकवचनं समीपे अकारान्तः नपुंसकलिङ्गः समीप शब्दः सप्तमी विभक्तिः एकवचनं न अव्ययः वा अव्ययः इति अव्ययः। कः विशेषणं जलाशयः विशेष्यः। तरोः शिखरः तरुशिखरः तं तरुशिखरम्। हे वत्स, वृक्ष के शिखर पर चढ़कर देखो चारों ओर कोई जलाशय समीप में है या नहीं। तदग्रजस्य वचनम् आकर्ण्य सहदेवः शीघ्रं वृक्षम् आरोहत् सूर्यकिरणैः प्रकाशमानं कासारं च अनतिदूरे अपश्यत्। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनम् अग्रजस्य अकारान्तः पुल्लिङ्गः अग्रज शब्दः षष्ठी विभक्तिः एकवचनं वचनम् अकारान्तः नपुंसकलिङ्ग वचन शब्दः द्वितीया विभक्तिः एकवचनम् आकर्ण्य अव्ययः सहदेवः अकारान्तः पुल्लिङ्गः सहदेव शब्दः प्रथमा विभक्तिः एकवचनं शीघ्रम् अव्ययः वृक्षम् अकारान्तः पुल्लिङ्गः वृक्ष शब्दः द्वितीया विभक्तिः एकवचनम् आरोहत् आङ् पूर्वक रुह बीज जन्मनि प्रादुर्भावे च धातुः लङ् लकार प्रथमपुरुषः एकवचनं सूर्यकिरणैः अकारान्तः पुल्लिङ्गः सूर्यकिरण शब्दः तृतीया विभक्तिः बहुवचनं प्रकाशमानम् अकारान्तः पुल्लिङ्गः प्रकाशमान शब्दः द्वितीया विभक्तिः एकवचनं कासारम् अकारान्तः पुल्लिङ्गः कासार शब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः अनतिदूरे अकारान्तः नपुंसकलिङ्ग अनतिदूर शब्दः सप्तमी विभक्तिः एकवचनम् अपश्यत् दृश्यप्रेक्षणे धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। तत् विशेषणं वचनं विशेष्यः। प्रकाशमानं विशेषणं कासारं विशेष्यः। सूर्यस्य किरणः सूर्यकिरणः तैः सूर्यकिरणैः। उस अग्रज के वचन को सुनकर सहदेव शीघ्र वृक्ष पर चढ़ा और पास ही सूर्य किरणों से प्रकाशमान तालाब को देखा। तम तडागम प्राप्य जलम पातुम सहदेवः यावद्धस्तो प्रासारयत् तावदेव रक्तशिखां मस्तके धारयन् शुभ्रवर्णः कञ्चित् क्रौञ्चो वदत्। तम सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं तडागम् अकारान्तः पुल्लिङ्गः तडाग शब्दः द्वितीया विभक्तिः एकवचनं प्राप्य अव्ययः जलम् अकारान्तः नपुंसकलिङ्ग जल शब्दः द्वितीया विभक्तिः एकवचनं पातुम् अव्ययः सहदेवः अकारान्तः पुल्लिङ्गः सहदेव शब्दः प्रथमा विभक्तिः एकवचनं यावत् अव्ययः हस्तौ अकारान्तः पुल्लिङ्गः हस्तशब्दः द्वितीया विभक्तिः द्विवचनं प्रासारयत् प्रपूर्वक सारी धातुः लङ् लकार प्रथमपुरुषः एकवचनं तावत् अव्ययः एव अव्ययः रक्तशिखाम् आकारान्तः स्त्रीलिङ्गः रक्तशिखा शब्दः द्वितीया विभक्तिः एकवचनं मस्तके अकारान्तः नपुंसकलिङ्ग मस्तक शब्दः सप्तमी विभक्तिः एकवचनं धारयन् तकारान्तः पुल्लिङ्गः धारयत् शब्दः प्रथमा विभक्तिः
एकवचनं शुभ्रवर्णः अकारान्तः पुल्लिङ्गः शुभ्रवर्णशब्दः प्रथमा विभक्तिः एकवचनं कश्चित् अव्ययः क्रौञ्चः अकारान्तः पुल्लिङ्गः क्रौञ्चशब्दः प्रथमा विभक्तिः एकवचनम् अवदत् वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं तं विशेषणं तडागं विशेष्यः शुभ्रवर्णः कश्चित् विशेषणे क्रौञ्चः विशेष्यः रक्ता च सा शिखा च रक्तशिखा तां रक्तशिखां शुभ्रः वर्णः यस्य सः शुभ्रवर्णः उस तालाब को प्राप्त होकर जल पीने के लिए सहदेव जैसे ही हाथ फैलाया वैसे ही रक्तशिखा को मस्तक पर धारण करता हुआ सफ़ेद रंग का कोई पक्षी बोला, विरमरे वत्स पयपानाद विरम विरम रमुक् क्रीडायां धातुः विपूर्वक रमुक् क्रीडायां धातुः लोट लकार मध्यम पुरुषः एकवचनं रे अव्ययः वत्स अकारान्तः पुल्लिङ्गः वत्सशब्दः संबोधन प्रथमा विभक्तिः एकवचनं पयः पानात् अकारान्तः नपुंसकलिङ्ग पयः पानशब्दः पंचमी विभक्तिः एकवचनं विरम विपूर्वक रमुक् क्रीडायां धातुः लोट लकार मध्यम पुरुषः एकवचनं पयसः पानं पयः पानं तस्मात् पयः पानात् हे वत्स रुको जल पीने से रुको। प्रथमं ब्रूहि मे प्रश्नानाम् उत्तराणि प्रथमम् अकारान्तः नपुंसकलिङ्ग प्रथमशब्दः प्रथमा विभक्तिः एकवचनं ब्रूहि ब्रूहि व्यक्तायां वाचि धातुः लोट लकार मध्यमपुरुषः एकवचनं मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं प्रश्नानाम् अकारान्तः पुल्लिङ्गः प्रश्नशब्दः षष्ठी विभक्तिः बहुवचनम् उत्तराणि अकारान्तः नपुंसकलिङ्ग उत्तरशब्दः द्वितीया विभक्तिः बहुवचनं। पहले मेरे प्रश्नों के उत्तर दो। अनन्तरं पिब सुखेन जलम इति अनन्तरम् अकारान्तः नपुंसकलिङ्ग अनन्तरशब्दः प्रथमा विभक्तिः एकवचनं पिब पापाने धातुः लोट लकार मध्यम पुरुषः एकवचनं सुखेन अकारान्तः नपुंसकलिङ्ग सुखशब्दः तृतीया विभक्तिः एकवचनं जलम अकारान्तः नपुंसकलिङ्ग जलशब्दः द्वितीया विभक्तिः एकवचनम् इति अव्ययः। बाद में सुख से जल पियो ऐसा। त्रिशाकुलः सहदेवः इदं वचनम् अनादृत्य पर्याप्तं जलमपिबत् तत्क्षणं च तत्र मृतः सन् अपतत्। त्रिशाकुलः अकारान्तः पुल्लिङ्गः त्रिशाकुलशब्दः प्रथमा विभक्तिः एकवचनं सहदेवः अकारान्तः पुल्लिङ्गः सहदेवशब्दः प्रथमा विभक्तिः एकवचनम् इदं सर्वनाम नपुंसकलिङ्ग इदं शब्दः द्वितीया विभक्तिः एकवचनं वचनम् अकारान्तः नपुंसकलिङ्ग वचनशब्दः द्वितीया विभक्तिः एकवचनम् अनादृत्य अव्ययः पर्याप्तम् अकारान्तः नपुंसकलिङ्ग पर्याप्तशब्दः द्वितीया विभक्तिः एकवचनं जलम् अकारान्तः नपुंसकलिङ्ग जलशब्दः द्वितीया विभक्तिः एकवचनम् अपिबत् पापाने धातुः लङ् लकार प्रथमपुरुषः एकवचनं तत्क्षणम् अकारान्तः पुल्लिङ्गः तत्क्षणशब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः तत्र अव्ययः मृतः अकारान्तः पुल्लिङ्गः मृतशब्दः प्रथमा विभक्तिः एकवचनं सन् तकारान्तः पुल्लिङ्गः सत् शब्दः प्रथमा विभक्तिः एकवचनम् अपतत् पत्तलृगतौ धातुः लङ् लकार प्रथमपुरुषः एकवचनं। त्रिशाकुलः विशेषणं सहदेवः विशेष्यः इदं विशेषणं वचनं विशेष्यः पर्याप्तं विशेषणं जलं विशेष्यः। मृतः सन् विशेषणे त्रिशया आकुलः त्रिशाकुलः प्यास से व्याकुल सहदेव इस वचन को अनादर करके पर्याप्त जल पिया और उसी क्षण वहाँ मृत होकर गिर गया। ततश्चिरं सहदेवो अनागत इति ज्ञात्वा तमेव कासारमागतः नकुलः। ततः अव्ययः चिरं
अव्ययः सहदेवः अकारान्तः पुल्लिङ्गः सहदेव शब्दः प्रथमा विभक्तिः एकवचनम् अनागतः अकारान्तः पुल्लिङ्गः अनागतशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः ज्ञात्वा अव्ययः तं सर्वनामपुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनम् एव अव्ययः कासारम् अकारान्तः पुल्लिङ्गः कासारशब्दः द्वितीया विभक्तिः एकवचनम् आगतः अकारान्तः पुल्लिङ्गः आगतशब्दः प्रथमा विभक्तिः एकवचनं नकुलः अकारान्तः पुल्लिङ्गः नकुलशब्दः प्रथमा विभक्तिः एकवचनम् तं विशेषणं कासारं विशेष्यः। उसके बाद बहुत समय तक सहदेव नहीं आया ऐसा जानकर नकुल उसी तालाब को आया। तत्र सहदेवं गतासुं वीक्ष्य शोकार्तः स बहु व्यलपत्। तत्र अव्ययः सहदेवम् अकारान्तः पुल्लिङ्गः सहदेव शब्दः द्वितीया विभक्तिः एकवचनं गतासुम् उकारान्तः पुल्लिङ्गः गतासु शब्दः द्वितीया विभक्तिः एकवचनं वीक्ष्य अव्ययः शोकार्तः अकारान्तः पुल्लिङ्गः शोकार्थशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं बहु अव्ययः व्यलपत् विपूर्वक लभ व्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। गतासुं विशेषणं सहदेवं विशेष्यः। गताः असभो यस्य सः गतासुः तं गतासुं शोकेन आर्तः शोकार्तः। वहाँ सहदेव को मरा हुआ देखकर शोकार्त वह बहुत रोया। क्रौञ्चस्तमपि कथितवान् क्रौञ्चः अकारान्तः पुल्लिङ्गः क्रौञ्च शब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनामपुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः कथितवान् तकारान्तः पुल्लिङ्गः कथितवत् शब्दः प्रथमा विभक्तिः एकवचनं। क्रौञ्च उसको भी कहा। प्रथमं मा स्पृश उदकं प्रथमम् अकारान्तः नपुंसकलिङ्ग प्रथमशब्दः प्रथमा विभक्तिः एकवचनं मा अव्ययः स्पृश संस्पर्शने धातुः लोट्लकार मध्यमपुरुषः एकवचनम् उदकम् अकारान्तः नपुंसकलिङ्ग उदक शब्दः द्वितीया विभक्तिः एकवचनं। पहले जल को मत छुओ मह्यम देहि प्रतिवचनम् इति मह्यम सर्वनाम अस्मत् शब्दः चतुर्थी विभक्तिः एकवचनं देहि दुदानि धाने धातुः लोट्लकार मध्यमपुरुषः एकवचनं प्रतिवचनम् अकारान्तः नपुंसकलिङ्ग प्रतिवचनशब्दः द्वितीया विभक्तिः एकवचनम् इति अव्ययः। मुझे प्रतिवचन दो। नकुलोऽपि तस्मिन् न भयितो नाभवत् पिपासार्दितो जलप्राशनमारभत सपद्येव अम्रियत च। नकुलः अकारान्तः पुल्लिङ्गः नकुलशब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः तस्मिन् सर्वनाम नपुंसकलिङ्ग तत् शब्दः सप्तमी विभक्तिः एकवचनम् अवहितः अकारान्तः पुल्लिङ्गः अवहितशब्दः प्रथमा विभक्तिः एकवचनं न अव्ययः अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं पिपासार्दितः अकारान्तः पुल्लिङ्गः पिपासार्दितशब्दः प्रथमा विभक्तिः एकवचनं जलप्राशनम् अकारान्तः नपुंसकलिङ्ग जलप्राशनशब्दः द्वितीया विभक्तिः एकवचनम् आरभत आङ्पूर्वक रभराभस्य धातुः लङ्लकार प्रथमपुरुषः एकवचनं सपदि अव्ययः एव अव्ययः अम्रियत मृङ् प्राणत्यागे धातुः लङ्लकार प्रथमपुरुषः एकवचनं च अव्ययः। पिपासया अर्दितः पिपासार्दितः जलस्य प्राशनं जलप्राशनं तत् जलप्राशनम्। नकुल भी उस पर मग्न नहीं हुआ प्यास से पीड़ित जल को पीना प्रारंभ किया और शीघ्र ही मर गया। ततो भीमार्जुनावपि तत्र गतौ ततः अव्ययः भीमार्जुनौ अकारान्तः पुल्लिङ्गः भीमार्जुनशब्दः प्रथमा विभक्तिः द्विवचनम् अपि अव्ययः तत्र अव्ययः गतौ अकारान्तः पुल्लिङ्गः गतशब्दः प्रथमा विभक्तिः द्विवचनं। भीमश्च अर्जुनश्च भीमार्जुनौ उसके बाद
भीम और अर्जुन भी वहाँ गए। कृतपानौ तावपि च पतितौ गतप्राणौ भूम्यां। कृतपानौ अकारान्तः पुल्लिङ्गः कृतपानशब्दः प्रथमा विभक्तिः द्विवचनं तौ सर्वनामपुल्लिङ्गः तत्शब्दः प्रथमा विभक्तिः द्विवचनम् अपि अव्ययः च अव्ययः पतितौ अकारान्तः पुल्लिङ्गः पतितशब्दः प्रथमा विभक्तिः द्विवचनं गतप्राणौ अकारान्तः पुल्लिङ्गः गतप्राणशब्दः प्रथमा विभक्तिः द्विवचनं भूम्याम् इकारान्तः स्त्रीलिङ्गः भूमिशब्दः सप्तमी विभक्तिः एकवचनं। कृतं पानं येन सः कृतपानः तौ कृतपानौ। गताः प्राणाः यस्य सः गतप्राणः तौ गतप्राणौ। पानी पिए हुए वे दो भी मरकर भूमि पर गिर पड़े। तेन चिंताकुलः युधिष्ठिरः प्रस्थितः स्वयं जलमानेतुं। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं चिंताकुलः अकारान्तः पुल्लिङ्गः चिंताकुलशब्दः प्रथमा विभक्तिः एकवचनं युधिष्ठिरः अकारान्तः पुल्लिङ्गः युधिष्ठिरशब्दः प्रथमा विभक्तिः एकवचनं प्रस्थितः अकारान्तः पुल्लिङ्गः प्रस्थितशब्दः प्रथमा विभक्तिः एकवचनं स्वयं अव्ययः जलम अकारान्तः नपुंसकलिंग जलशब्दः द्वितीया विभक्तिः एकवचनं आनेतुम् अव्ययः। चिंताकुलः विशेषणं युधिष्ठिरः विशेष्यः प्रस्थितः विशेषणं। चिंतया आकुलः चिंताकुलः उससे चिंताकुल युधिष्ठिर स्वयं जल लाने के लिए प्रस्थान किया। तडागस्य तीरे चतुरो भ्रातॄन् गतासून् अवलोक्य भृशं शोकाकुलोऽसौ तेषां मुखेषु जलसेचनं कर्तुम् ऐच्छत्। तडागस्य अकारान्तः पुल्लिङ्गः तडागशब्दः षष्ठी विभक्तिः एकवचनं तीरे अकारान्तः नपुंसकलिङ्गः तीरशब्दः सप्तमी विभक्तिः एकवचनं चतुरः पुल्लिङ्ग रेफान्त पुल्लिङ्ग चतुर्शब्दः द्वितीया विभक्तिः बहुवचनं भ्रातॄन् ऋकारान्तः पुल्लिङ्गः भ्रातृशब्दः द्वितीया विभक्तिः बहुवचनं गतासून् उकारान्तः पुल्लिङ्गः गतासु शब्दः द्वितीया विभक्तिः बहुवचनम् अवलोक्य अव्ययः भृशम् अव्ययः शोकाकुलः अकारान्तः पुल्लिङ्गः शोकाकुलशब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं तेषां सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः बहुवचनं मुखेषु अकारान्तः नपुंसकलिङ्ग मुखशब्दः सप्तमी विभक्तिः बहुवचनं जलसेचनम् अकारान्तः नपुंसकलिङ्ग जलसेचनशब्दः द्वितीया विभक्तिः एकवचनं कर्तुम् अव्ययः ऐच्छत्। इषु इच्छायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं। चतुरः विशेषणं भ्रातॄन् विशेष्यः गतासून् विशेषणम्। शोकेन आकुलः शोकाकुलः जलस्य सेचनम जलसेचनम तत् जलसेचनम। तालाब के तट पर मरे हुए चारों भाइयों को देखकर बहुत शोकाकुल वह उनके मुखों पर जल सेचन करने को चाहा। ततस्तेन क्रौंचेन उक्तं पूर्ववत् ततः अव्ययः तेन सर्वनाम पुल्लिङ्ग तत्शब्दः तृतीया विभक्तिः एकवचनं क्रौंचेन अकारान्तः पुल्लिङ्गः क्रौंचशब्दः तृतीया विभक्तिः एकवचनम् उक्तम् अकारान्तः नपुंसकलिङ्ग उक्तशब्दः प्रथमा विभक्तिः एकवचनं पूर्ववत् अव्ययः। उसके बाद उस क्रौंच के द्वारा पूर्ववत् कहा गया। तदाकर्ण्य जितेन्द्रियः सह धर्मराजस्तं प्रार्थयत तत् सर्वनाम नपुंसकलिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनम् आकर्ण्य अव्ययः जितेन्द्रियः अकारान्तः पुल्लिङ्गः जितेन्द्रिय शब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं धर्मराजः अकारान्तः पुल्लिङ्गः धर्मराजशब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनाम पुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनं प्रार्थयत। प्रपूर्वक अर्थ उपयाच्यायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं। जितेन्द्रियः सः विशेषणे धर्मराजः विशेष्यः। जितानि इन्द्रियाणि येन सः जितेन्द्रियः। धर्मस्य राजा धर्मराजः।
उसको सुनकर जितेंद्रिय वह धर्मराज उससे प्रार्थना किया। उच्यन्तां भो भवतः प्रश्नाः। उच्यन्तां वच परिभाषणे धातुः लोट् लकार प्रथमपुरुषः एकवचनं भो अव्ययः भवतः सर्वनाम पुल्लिंग भवतु शब्दः षष्ठी विभक्तिः एकवचनं प्रश्नाः अकारान्तः पुल्लिंगः प्रश्नशब्दः प्रथमा विभक्तिः बहुवचनम्। आपके प्रश्नों को बोलो। केनापि महात्मना भवता भाव्यम। केन सर्वनाम पुल्लिंग तत् किम शब्दः तृतीया विभक्तिः एकवचनम् अपि अव्ययः महात्मना। नकारान्तः पुल्लिंगः महात्मन शब्दः तृतीया विभक्तिः एकवचनं भवता। सर्वनाम पुल्लिंग भवतु शब्दः तृतीया विभक्तिः एकवचनं भाव्यम्। अकारान्तः नपुंसकलिंग भाव्य शब्दः प्रथमा विभक्तिः एकवचनम्। आप कोई महात्मा होना चाहिए। न सामान्याः खगाः एवं भाषन्ते इति। न अव्ययः सामान्याः अकारान्तः पुल्लिंगः सामान्य शब्दः प्रथमा विभक्तिः बहुवचनं खगाः अकारान्तः पुल्लिंगः खग शब्दः प्रथमा विभक्तिः बहुवचनम् एवं अव्ययः भाषन्ते भाषाव्यक्तायां वाचि धातुः लट् लकार प्रथमपुरुषः बहुवचनम् इति अव्ययः। सामान्याः विशेषणं खगाः विशेष्यः। सामान्य पक्षी ऐसे नहीं बोलते हैं ऐसा। क्रौंचः कथम नु पंडितो भवेन् मनुजः। कथम अव्ययः नु अव्ययः पंडितः अकारान्तः पुल्लिंगः पंडित शब्दः प्रथमा विभक्तिः एकवचनं भवेत् भूसत्तायां धातुः विधिलिंग लकार प्रथमपुरुषः एकवचनं मनुजः अकारान्तः पुल्लिंगः मनुज शब्दः प्रथमा विभक्तिः एकवचनं। मनुष्य पंडित कैसे होवे। वेदविद्यायाः खलु अभ्यसनेन। वेदविद्यायाः आकारान्तः स्त्रीलिंगः वेदविद्या शब्दः षष्ठी विभक्तिः एकवचनं खलु अव्ययः अभ्यसनेन। अकारान्तः नपुंसकलिंग अभ्यसन शब्दः तृतीया विभक्तिः एकवचनं। वेद विद्याओं के अभ्यास से। कः असौ धनसंपन्नः सुभूषितोपि श्रीमान् न भवेत्। कः सर्वनाम पुल्लिंग किम शब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिंग अदस् शब्दः प्रथमा विभक्तिः एकवचनं धनसंपन्नः अकारान्तः पुल्लिंगः धनसंपन्न शब्दः प्रथमा विभक्तिः एकवचनं सुभूषितः अकारान्तः पुल्लिंगः सुभूषित शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः श्रीमान् तकारान्तः पुल्लिंगः श्रीमत् शब्दः प्रथमा विभक्तिः एकवचनं न अव्ययः भवेत् भूसत्तायां धातुः विधिलिंग लकार प्रथमपुरुषः एकवचनं। धनेन संपन्नः धनसंपन्नः सुष्ठुभूषितः सुभूषितः। वह कौन धन संपन्न सुभूषित भी श्रीमान नहीं होवे। धर्मः यो नाम दीनेभ्यः न ददाति द्रव्यम। यह सर्वनाम पुल्लिंग यत् शब्दः प्रथमा विभक्तिः एकवचनं नाम अव्ययः दीनेभ्यः। अकारान्तः पुल्लिंगः दीन शब्दः चतुर्थी विभक्तिः बहुवचनं न अव्ययः ददाति। डुदाय दाने धातुः लट्लकार प्रथमपुरुषः एकवचनं द्रव्यम् अकारान्तः नपुंसकलिंग द्रव्य शब्दः द्वितीया विभक्तिः एकवचनं। जो दीनों को धन नहीं देता है। किम खलु तत् स्यात् यद् विश्वस्मादपि गुरुतरं मेघादपि च उच्चतरम्। किम सर्वनाम नपुंसकलिंग किम शब्दः प्रथमा विभक्तिः एकवचनं खलु अव्ययः तत् सर्वनाम नपुंसकलिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं स्यात् असभुवि धातुः विधिलिंग लकार प्रथमपुरुषः एकवचनं यत् सर्वनाम नपुंसकलिंग यत् शब्दः प्रथमा विभक्तिः एकवचनं विश्वस्मात्। सर्वनाम पुल्लिंग विश्व शब्दः पंचमी विभक्तिः एकवचनम् अपि अव्ययः गुरुतरम गुरुतरम् अकारान्तः नपुंसकलिंग गुरुतर शब्दः प्रथमा विभक्तिः एकवचनं मेघात् अकारान्तः पुल्लिंगः मेघ शब्दः पंचमी विभक्तिः एकवचनम् अपि अव्ययः च अव्ययः उच्चतरम् अकारान्तः नपुंसकलिंग उच्चतर शब्दः प्रथमा विभक्तिः एकवचनम्। वह क्या होवे जो सबसे भारी और मेघों से भी ऊंचा। नूनम माता पित्रोर वात्सल्यम। नूनम अव्ययः माता पित्रोः। ऋकारान्तः पुल्लिंगः माता पितृशब्दः
षष्ठी विभक्ति द्विवचनम वात्सल्यम अकारान्तः नपुंसकलिंग वात्सल्य शब्द प्रथमा विभक्ति एकवचनम माता च पिता च माता पितरौ तयोः माता पित्रोः। निश्चय से माता पिता का वात्सल्य। कस्य नयने न कदापि निमीलतः कस्य सर्वनाम पुल्लिंग किम शब्दः षष्ठी विभक्ति एकवचनम नयने। अकारान्तः नपुंसकलिंग नयन शब्दः प्रथमा विभक्ति द्विवचनम न अव्ययः कदा अव्ययः अपि अव्ययः निमीलतः निपूर्वक मील निमेषणे धातुः लट्टकार प्रथम पुरुषः द्विवचनम। किसके आँख कभी बंद नहीं होते हैं मत्स्यस्य। अकारान्तः पुल्लिंगः मत्स्य शब्दः षष्ठी विभक्ति मत्स्य शब्दः षष्ठी विभक्ति एकवचनम। कौसौ सुख प्राप्तेर्मार्गः कः सर्वनाम पुल्लिंग किम शब्दः प्रथमा विभक्ति एकवचनम असौ। सर्वनाम पुल्लिंग अदस् शब्दः प्रथमा विभक्ति एकवचनम सुख प्राप्तेः। इकारान्तः स्त्रीलिंगः सुख प्राप्ति शब्दः षष्ठी विभक्ति एकवचनम। मार्गः अकारान्तः पुल्लिंगः मार्ग शब्दः प्रथमा विभक्ति एकवचनम। वह कौन सा सुख प्राप्ति का मार्ग है। सत्यवचनम भूतदया च। सत्यवचनम अकारान्तः नपुंसकलिंग सत्यवचन शब्दः प्रथमा विभक्ति एकवचनम भूतदया। आकारान्तः स्त्रीलिंगः भूतदया शब्दः प्रथमा विभक्ति एकवचनम च अव्ययः। सत्यस्य वचनम सत्यवचनम भूतेषु दया भूतदया। सत्यवचन और प्राणियों पर दया करना। किम नाम ब्राह्मणस्य सत्स्वरूपम। किम सर्वनाम नपुंसकलिंग किम शब्दः प्रथमा विभक्ति एकवचनम नाम। नकारान्तः नपुंसकलिंग नामन शब्दः प्रथमा विभक्ति एकवचनम। ब्राह्मणस्य अकारान्तः पुल्लिंगः ब्राह्मण शब्दः षष्ठी विभक्ति एकवचनम। सत्स्वरूपम अकारान्तः नपुंसकलिंग सत्स्वरूप शब्दः प्रथमा विभक्ति एकवचनम। स्वस्य रूपम स्वरूपम सच्चासो सच्चादः स्वरूपम च सत्स्वरूपम। ब्राह्मण का सत्स्वरूप क्या है। न केवलम वेद पठनम नापि संध्यावंदनम। न अव्ययः केवलम अकारान्तः नपुंसकलिंग केवल शब्दः प्रथमा विभक्ति एकवचनम वेद पठनम। अकारान्तः नपुंसकलिंग वेद पठन शब्दः प्रथमा विभक्ति एकवचनम न अव्ययः अपि अव्ययः संध्यावंदनम। अकारान्तः नपुंसकलिंग संध्यावंदन शब्दः प्रथमा विभक्ति एकवचनम। वेदस्य पठनम वेद पठनम। संध्यायाः वंदनम संध्यावंदनम संध्याया वंदनम संध्यावंदनम। न केवल वेद पठन वेद का पढ़ना न ही संध्या वंदन। परम सदाचारः परम अकारान्तः नपुंसकलिंग परशब्दः प्रथमा विभक्ति एकवचनम सदाचारः। अकारान्तः पुल्लिंगः सदाचार शब्दः प्रथमा विभक्ति एकवचनम। पर सदाचार। प्रीतोस्मि तव उत्तरैः। प्रीतः अकारान्तः पुल्लिंगः प्रीत शब्दः प्रथमा विभक्ति एकवचनम। अस्मि असभुवि धातुः लट्लकार उत्तम पुरुषः एकवचनम। तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्ति एकवचनम उत्तरैः। अकारान्तः नपुंसकलिंग उत्तर शब्दः तृतीया विभक्ति एकवचनम। तेरे उत्तरों से प्रसन्न हूँ। वरम वृणीष्व जलम च पिब। वरम अकारान्तः पुल्लिंगः वर शब्दः द्वितीया विभक्ति एकवचनम। वृणीष्व वृणीवर्णे धातुः लोट लकार मध्यम पुरुषः एकवचनम। जलम अकारान्तः नपुंसकलिंग जल शब्दः द्वितीया विभक्ति एकवचनम च अव्ययः। पिब पापाने धातुः लोट लकार मध्यम पुरुषः एकवचनम। वर मांगो और जल पियो। जीवंतु में चत्वारो भ्रातरस्तव कृपया। जीवंतु जीव प्राण धारणे धातु लोट लकार प्रथम पुरुषः बहुवचनम। में सर्वनाम अस्मत् शब्दः षष्ठी विभक्ति एकवचनम चत्वारः। रेफान्त पुल्लिंग चतुर शब्दः प्रथमा विभक्ति बहुवचनम। भ्रातरः ऋकारान्तः पुल्लिंगः भ्रातृ शब्दः प्रथमा विभक्ति बहुवचनम। तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्ति एकवचनम। कृपया आकारान्तः स्त्रीलिंगः कृपा शब्दः तृतीया विभक्ति एकवचनम। आपकी कृपा से मेरे चारों भाई जीवित होवें। तथास्तु तथा अव्ययः अस्तु असभुवि धातु लोट लकार प्रथम पुरुषः एकवचनम। वैसे ही हुए।
तत्क्षणं संज्ञां लब्ध्वा उदतिष्ठन् युधिष्ठिरस्य अनुजाः। तत्क्षणम् अकारान्तः पुल्लिङ्गः, तत्क्षण शब्दः द्वितीया विभक्तिः एकवचनं संज्ञाम्। आकारान्तः स्त्रीलिङ्गः, संज्ञा शब्दः द्वितीया विभक्तिः एकवचनं लब्ध्वा, लब्ध्वा अव्ययः उदतिष्ठन्। उत्पूर्वक स्थागतिनिवृत्तो धातुः लङ्लकार प्रथमपुरुषः बहुवचनं युधिष्ठिरस्य। अकारान्तः पुल्लिङ्गः युधिष्ठिरशब्दः षष्ठी विभक्तिः एकवचनम् अनुजाः। अकारान्तः पुल्लिङ्गः अनुजशब्दः प्रथमा विभक्तिः बहुवचनम्। उसी क्षण युधिष्ठिर के अनुज चेतना को प्राप्त होकर उठे। सर्वे यथेष्टं तन्निर्मलोदकं पीत्वा द्रौपद्यै किञ्चिदानयन् सुखेन च तत्सरसः समीपे निवासम् अकुर्वन्। सर्वे सर्वनाम पुल्लिंग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं यथेष्टम्। अकारान्तः नपुंसकलिंग यथेष्ट शब्दः द्वितीया विभक्तिः एकवचनं तत्। सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं निर्मलोदकम्। अकारान्तः नपुंसकलिंग निर्मलोदक शब्दः द्वितीया विभक्तिः एकवचनं पीत्वा अव्ययः द्रौपद्यै। ईकारान्तः स्त्रीलिंगः द्रौपदी शब्दः चतुर्थी विभक्तिः एकवचनं किंचित् अव्ययः आनयन्। आङ्पूर्वक णीय प्रापणे धातुः लङ् लकार प्रथमपुरुषः बहुवचनं सुखेन। अकारान्तः नपुंसकलिंग सुखशब्दः तृतीया विभक्तिः एकवचनं च अव्ययः तत्। तत्सरसः। सकारान्तः नपुंसकलिंग तत्सरस शब्दः षष्ठी विभक्तिः एकवचनं समीपे। अकारान्तः नपुंसकलिंग समीप शब्दः सप्तमी विभक्तिः एकवचनं निवासम्। अकारान्तः पुल्लिंगः निवास शब्दः द्वितीया विभक्तिः एकवचनम् अकुर्वन्। डुक्रियकरणे धातुः लङ् लकार प्रथमपुरुषः बहुवचनं। यथेष्टं तत् विशेषणे निर्मलोदकं विशेष्यः। सब यथेष्ट उस निर्मल जल को पीकर द्रौपदी के लिए थोड़ा लाए और सुख से उस तालाब के समीप निवास किए। इति चतुर्विंशः पाठः।